श्रीगुरुभ्यो नमः हरिः ओं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याय शर्वविघ्नो ॐ भक्तजनपूजाय विद्महे नारदमुन्याय धीमहे तन्नो सत्यनारायणप्रचोदयात् सरस्वति नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामहे क्षेत्रर्भवतु मे सदा तत्पुरुषाय विद्महे मगासेनाय धीमहे तन्नो ॐ भगं यजामगे सुगन्ते पुष्टिवर्धनम् उर्वारुहमिव बन्धनात् मृत्योर्मुक्षीय मामृधात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहे तन्नो रुद्रप्रचोदयात् ॐ नमो भगवते वासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशाय त्रैलोक्यनाथाय श्रीमहाविष्णुवे नमः ॐ वासुदेवाय विद्महे रुक्मिणि वल्लभाय धीमहे तन्नो कृष्णप्रचोदयात् ॐ तुलसीयाय विद्महे त्रिपुरारीयाय धीमहे तन्नो तुलसी प्रचोदयात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहे तन्नो दण्डे प्रचोदयात् ॐ महादेवी च विद्महे कुसुमपुत्री य धीमहे तन्नो वासविप्रचोदयात् ॐ वेङ्कटेशाय विद्महे श्रीमन्नाथाय धीमहे तन्नो श्रीचक्रप्रचोदयात् श्रीराम राम, राम रामेधि रमे रामे मनोरमे सहस्रणा मतद्दुल्यं रामनाम वरानने श्रीराम राम रामेदि रमे रामे मनोरमे सहस्रणा मतद्दुल्यं रामनाम वरानने श्रीराम राम रामेदि रमे रामे मनोरमे सहस्रणा मतद्दुल्यं रामनाम वरा लये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ ह्रीं श्रीं महालक्ष्मीयै नमः ॐ उक्रनरसिंहाय विद्महे श्रीमन्नाथाय धीमहे तन्नो नरसिंहप्रचोदया लक्ष्मीय वित्त मागे विष्णु बत्तनीय दी मागे तन्नो लक्ष्मी प्रजोदया ओम अचन्य ये वित्त मागे वायु पुत्र तन्नो गणुमान प्रजोदया गुरुब्रह्म गुरुकृष्ण गुरुदेवो महेश्वर गुरुशास्त्रब्रह्मं दस्मै श्रीगुरुवे नमगे श्रीमान् वेङ्कटनाथाय कविताकृगेश्वरी वेदान्ताचार्य भव्यो मे सन्निधत्तं कृते ॐ नारायणाय विद्महे वासुदेवाय धीमहे तन्नो वैष्णप्रचोदय सर्वमङ्गलमाङ्गल्य शिवे शर्वार्थशातिके शरण्यत्र्यम्बके देवि नारायणि नमोस्तु ते सर्वमङ्गलमाङ्गल्य शिवे शर्वार्थशातिके शरण्यत्र्यम्बके देवि नारायलि नमोस्तु ते सर्वमङ्गलमङ्गल्य शिवे शर्वार्थशातिके शरण्यत्र्यम्बके देवि नर